आरम्भं करोतु महोदय। वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। धन्यवादः महोदय। अस्तु, गतसप्ताहे प्रादिसमासस्य विषये प्रश्नत्रयमासीत्। प्रादिसमासः इत्युक्ते यत्र पूर्वपदं प्रादयः सन्ति, नो चेत् उपसर्गाः सन्ति, उत्तरपदं सुबन्तं किमपि सुबन्तः भवति, कोऽपि सुबन्तः भवति। यथा प्रगतः आचार्यः, प्राचार्यः, अभिगतः मुखम्, अभिमुखः। अत्र एकः प्रश्नः आसीत्, अभिगतं मुखं न वा इति। अत्र किञ्चित् वक्तुम् इच्छामि। प्रप्रथमं साधारणतया तत्पुरुषसमासे उत्तरपदस्य प्राधान्यं भवति। उत्तरपदार्थस्य उत्तरपदस्य लिङ्गमाश्रित्य समस्तपदस्य लिङ्गं भवति। परन्तु अत्र प्रादिसमासे भिन्नः अस्ति। पूर्वपदस्य लिङ्गं किं भवति तदेव समस्तपदस्य लिङ्गमपि भवति। यथा प्रगतः आचार्यः, प्राचार्यः, प्रगता आचार्यः, प्राचार्या इति। द्वितीयं विषयम् अस्ति, पूर्वोत्तरपदयोः विशेषणभावः सर्वत्र नास्ति। उदाहरणार्थम् अतिक्रान्तः देवम् अतिदेवः। अर्थः कः? कोऽपि अस्ति पुरुषः, सः देवम् अतिक्रान्तः अस्ति। सो ही सर्पास्ड द देव, देवम् अतिक्रान्तः सः, अतः सः अतिदेवः। यदि कोऽपि कापि स्त्री अस्ति, सा देवम् अतिक्रान्ता अस्ति, सा अतिदेवा अस्ति। एवमेव नपुंसकलिङ्गे अपि अतिक्रान्तं देवम् अतिदेवम्। महोदय, कृपया एकवारं पुनर् आगतुं शक्नोति वा? अतिक्रान्तः इति पदस्य अर्थः? One who has surpassed आङ्ग्लभाषया. ओके, धन्यवादः. So if we take that, then अभिगतः मुखम् अभिमुखः, कोऽपि पुरुषः अस्ति, सः मम शरीरस्य पूर्वे अभिमुखं सः अस्ति। सो सः अभिमुखः। सो अभिगतः मुखं मम मुखस्य सः अभिगतः। सो सः अभिगतः मुखम् अभिमुखः। यदि स्त्री अस्ति चेत् अभिगता मुखम् अभिमुखा। सो somebody, some woman who's in front of my face, so अभिमुखा। अभिगतं मुखम् अभिमुखं, सो मम मित्रम् अभिमुखम् अस्ति, मम अभिमुखम् अस्ति। So my friend is sitting in front of me, so अभिगतं मुखम् अभिमुखम्। अतः
अत्र यदि अभिमुखः इति वक्तुम् इच्छामः चेत् अभिगतः मुखम् एव. सो इट इज नॉट ए विशेष विशेषण भावः. अवगतम्? अवगतम्. Ah. बहु कठिनम्. So all these nai samasas, the entire category of nai prabhutaya, they are तेषां सूत्राणि अधिकानि सन्ति. सो अतः एव पुस्तके अपि न्यूनानि एव उदाहरणानि दत्तानि. सो परीक्षार्थं we have to look at a few commonly used padas and see how they are. That's all. परीक्षार्थं न महोदय, परन्तु अवगमनार्थम्. Avagamanartham, we have to find some teacher who can teach us through sutras. अहं तु न एवं पठितवान्. अस्तु. अत्र प्रपितामहः इत्यस्य विग्रहं किम् इति अपि प्रश्नः अस्ति. प्रायः रुक्मिणी महोदया एव उक्तवती प्रगतः पितामहः प्रपितामहः इति. सत्यमेव. यः पितामहः यस्य पितामहस्य पौत्रस्य पुत्रः जातः स प्रपितामहः. सो प्रगतः पितामहः इति विग्रहः. सत्यम्. महोदय, in Vyoma class, this Soumya Bhagini is teaching Samasaha. Tatra the Samasa Chittur Sabhayaha Samasa Kusumavali Pustakam Asti. Tatra for each Samasa ekam shlokam asti. You know, he just started yesterday. It's very nice. I've enrolled in the class, but I can share that, or I'm sure you know that. न कक्षानन्तरं प्रेषयतु. मया न ज्ञातं. कृपया प्रेषयतु. अनन्तरं तृतीयः प्रश्नः आसीत्. यदि प्राचार्यः इत्यस्य प्रगतः आचार्यः इति विग्रहमस्ति, एषः मध्यमपदलोपः अस्ति वा इति. न. किमित्युक्ते किमर्थम् इत्युक्ते अत्र पूर्वपदं प्र इत्येव, उत्तरपदम् आचार्य. सो प्र आचार्य प्राचार्य. विग्रहवाक्ये किमर्थं प्रगतः आचार्यः अस्ति चेत् अर्थं बोधयितुम् अत्र प्रगतः आचार्यः अस्ति. परन्तु पूर्वपदं प्र उत्तरपदम् आचार्य, अत्र किमपि कोऽपि लोपः नास्ति. शाखप्रियः पार्थिवः यदि स्वीकुर्मः चेत् तस्य समस्तपदं किम्? शाकपार्थिवः. शाकपार्थिवः. अत्र पूर्वपदं शाकप्रियः, उत्तरपदं पार्थिव. समस्तपदे प्रिया इत्यस्य लोपः भवति. अतः सः समासः लोपसमासः. अत्र तु लोप नास्ति. पूर्वपदं प्र उत्तरपदम् आचार्य प्राचार्य. केवलम् अर्थं बोधयितुमेव गतः इति अत्र योजितमस्ति. प्रगतः आचार्यः. अवगतम्? महोदय. अस्तु.
अन्तिमः प्रश्नः आसीत् गतकक्षायाः, दुष्पुरुषः तस्य दुष्टः पुरुषः इति वक्तुं शक्नुमः वा इति। आम्, वक्तुं शक्नुमः। अत्र आम्, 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 नै प्रभृतये कुसमासे प्रत्येकतया अर्थावगमनार्थं कानिचन पदानि योजितानि। अतः फॉर एग्जाम्पल संस्कृतम् इत्यस्ति। संस्कृतं पदस्य विग्रहं किम्? सम्यक् कृतं संस्कृतं। सम्यक् कृतं। तत्र सम् इति पूर्वपदं, प्रादिसमासः, कृत कृदन्तः। सो सम्यक्, परन्तु विग्रहे सम्यक् अस्ति। ओन्ली फॉर अंडरस्टैंडिंग। एवमेव दुष्टः पुरुषः दुष्पुरुषः। I hope I answered all the questions from last class. यदि इतोपि प्रश्नाः सन्ति चेत् अनन्तरं वक्ष्यामि। अस्तु, अद्य मया शीघ्रं गन्तव्यम्, अतः केवलं अन्वयरचनां कृत्वा अद्य समापयामः। गतिसमासः इति अवशिष्यते, तस्य विषये अग्रिमसप्ताहे पठिष्यामः। अद्य केवलम् अन्वयरचनां कृत्वा कक्षायाः समापनं कुर्मः, यतः मम कार्यालये मेलनमस्ति। सो क्षम्यतां, किञ्चित् शीघ्रं मया गन्तव्यम्। अस्तु, रघुवंशस्य 26th श्लोकः अस्ति, 26तमः श्लोकः। तस्मात् पूर्वं गतसप्ताहे वयं किं दृष्टवन्तः? रघुवंशस्य विषये। पञ्चविंशतितमः श्लोके किम् अभवत्? कोऽपि न स्मरति वा? इत्थं व्रतं सः सः भार्या सह हाँ, दिलीपः व्रतं कृतवान्। हाँ, त्रिं विं हाँ, एकविंशति हाँ, दिन समये हाँ, नन्दिन्याः सेवया दिलीपः सुदक्षिणा च 21 दिनानि व्यतीतानि। So they spent 21 days in serving Nandini. तदनन्तरं किं भवति इति अस्मिन् अद्यतनश्लोके अस्ति। हर्ष महोदय, भवती कृपया पठतु। अन्ये धूरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गंगा प्रपातान्तविरुढ शष्पं गौरी गुरुर्गह्वरमा विवेश। किञ्चित् श्लोकं तु सुलभमेव, अर्थम् अतिसरलम् अस्ति। कानिचन दीर्घानि पदानि सन्ति, तत्रापि अन्तर्गतपदानि सुलभानि एव, समस्तपदानि किञ्चित् दीर्घानि सन्ति, अतः किञ्चित् भयं जातं, परन्तु अत्यन्तं सुलभः श्लोकः, अत्यन्तः सुलभः श्लोकः। प्रथमं पदं
पुनः पठतु महोदय। अन्ये धुरात्मानुचरस्य भावं जिज्ञास अस्तु, एकमेकं पदं स्वीकृत्य पठामः। अन्यद्युरात्मानुचरस्य पुनः अन्ये धुरात्मानुचरस्य धू न द्यु, द्यु अस्ति यत्र अन्येद्युरात्मानुचरस्य अन्यद्युः आत्मानुचरस्य आत्मानुचरस्य एतत् पदं मुनिहोमधेनुः मुनिहोमधेनुः अत्र गङ्गाप्रपातान्त विरूढशष्पम् गंगा प्रपात प्रपातान्त प्रपातान्त विरूढ शष्प गंगा प्रपातान्त विरूढ शष्प वदतु। गङ्गाप्रपातान्तविरूढशष्प प्रपातान्त पुनः गङ्गाप्रपातान्तविरूढशष्पम् गौरी गुरोर्गह्वरम् आविवेशः सत्यं, गौरी गह्वरम् आविवेश। गौरी गुरोर्गह्वरम् आविवेश। पठतु एतत् पदम्। गौरी गुरोर्गह्वरम् आविवेश। उत्तमं, सम्पूर्णं पठतु। अन्येषुरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्तविरूढशष्पं गौरी गुरोर्गह्वरम् आविवेश। उत्तमम्। अन्येद्युरात्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गंगा प्रपातान्त विरूढशष्पं गौरी गुरोर्गह्वरम् आविवेश। अत्र किम् अस्ति चेत् मुनिहोमधेनुः इत्युक्ते का अस्ति? मुनिहोमधेनुः का? नन्दिनी धेनुः नन्दिनी। अत्र धेनुः अस्ति, धेनोः विवरणमस्ति मुनिहोमधेनुः इति। धेनुः किं कृतवती? आविवेश। आविवेश इत्युक्ते एंटर संस्कृते प्रविशन्ति प्रविष्टवती। सत्यं, प्रविष्टवती धेनुः प्रविष्टवती। कं प्रविष्टवती? गह्वरम् गह्वरम् इत्युक्ते गुफा गुहा, संस्कृते गुहा। गुहाम् आविवेश, गुहां प्रविष्टवती। धेनुः गुहां प्रविष्टवती। दट इज द बेसिक वाक्यं। सर्व विशेषणं वा किमपि अन्यम् अस्ति, परन्तु मोस्ट बेसिक अर्थः वाक्यं धेनुः गह्वरम् आविवेश। धेनोः विवरणमस्ति मुनिहोमधेनुः। होम मुनिः, कः मुनिः अत्र? वसिष्ठमुनिः। वसिष्ठ मुनेः होमार्थं या धेनुः अस्ति सा मुनिहोमधेनुः अस्ति। सा कम् आविवेश, कं प्रविष्टवती? गह्वरं प्रविष्टवती। कीदृशं गह्वरं? गौरी गुरोः गह्वरं। गौरी गुरोः, गौरी इत्युक्ते का? पार्वती पार्वती। गौरी गुरोः, गौर्याः गुरुः कः?
अत्र हिमवान्, अस्मिन् सन्दर्भे हिमवान् तस्याः पिता। Mhm. अत्र पिता इत्यस्य स्थाने गुरुः इति उपयुज्यते। किमर्थम् अहं न जानामि, कोऽपि जानाति चेत् वदतु। आम् Pita is the Prathama Guru. सत्यं, पिता माता गुरु समानमेव, गुरुः एव, परन्तु अस्मिन् सन्दर्भे गुरुः इति किमर्थम् उपयुक्तवान् कालिदासेन न जानामि। अस्तु। गौरी गुरोः गह्वरं हिमालयस्य गह्वरम् आविवेश। अवगतम् अत्र? That's a beautiful expression, Mahodaya. सत्यं सत्यम्, एतत् पदम् अपि सुन्दरं पदमस्ति। Ayo. गङ्गा गङ्गा अस्ति, प्रपात पात प्रायः किम् अस्ति, तस्य अर्थः कः अस्ति? पात पात इत्युक्ते Falling down. हिंदी भाषायां वा प्रादेशिकभाषासु वा वाटर्फाल् इत्यस्य किम् अस्ति, पदं किम् अस्ति? Dodha. झरना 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 झरना। पात पात आगच्छति पदे। तेलुगु भाषायां जलपातम् इति अस्ति। अन्यासु भाषासु अपि अस्ति वा? प्रपात हिंदी झरना अस्ति। झरना एकमस्ति, जलपात् इति अपि अस्ति वा? अस्ति। अस्तु। गंगा प्रपात, गंगायाः किमपि जलपातमस्ति। अन्त, तस्य अन्ते। तस्य अन्ते किमस्ति? षष्पम् अस्ति। षष्पम् इत्युक्ते कोमलं ग्रासम्। उत्तमं। कोमलं ग्रासं, घासं, क्षम्यतां, कोमलं घासं, नूतनं तृणं, बालतृणं। कीदृशं घासं? विरूढं। विरूढम् इत्युक्ते उत्पन्नम्। उत्पन्नम्। गंगायाः जलपातस्य अन्ते नूतनं घासं विरूढमस्ति। अत्र जलपातस्य विषये वदति वा, शुष्पस्य विषये वदति वा, कस्य विषये अस्ति अत्र पदं? कस्य विषये वदति? धेनुः गह्वरं प्रविष्टवती। एतत् सम्पूर्णं पदं गह्वरस्य विशेषणम् अस्ति। कीदृशं गह्वरं? गंगा प्रपातान्त विरूढषष्पम्। या गुहा यस्यां विरूढानि षष्पानि सन्ति। So that guha in which that guha which is at the end of the waterfall from Ganga and in which new grass has grown. So tadasti guhayaha vivaranam. Ganga prapatanta virudha shashpam. Tadrusham gahwaram धेनुः आविवेश। अवगतम्? अस्तु। सामान्य अर्थः अस्ति, पठतु कृपया। अग्रिमदिने नन्दिनी दिलीपस्य भक्तेः दृढत्वं ज्ञातुं हिमालयस्य एकां गुहां प्रविष्टवती। अवगतम्? किमर्थं
सा आविवेश, सा जिज्ञासमाना अस्ति। कस्य विषये जिज्ञासमाना अस्ति? भावं ज्ञातुं। भावम् इत्युक्ते तस्य मनसि किम् अस्ति अस्मिन् सन्दर्भे, तस्य भक्तेः विषयं, दिलीपस्य मनसि कीदृशं कीदृशः भक्तिः अस्ति, हौ डिवोटेड ही इज टू हर इति जिज्ञासमाना अस्ति धेनुः। तत् ज्ञातुम् गह्वरम् आविवेश। पदविच्छेदं करोतु। अन्येदुः अन्येद्युः। दुः न द्युः। द्युः हाँ, अन्येद्युः अन्येद्युः इत्युक्ते अग्रिमदिने। अग्रिमदिने ओके हाँ, आत्मानो आत्मान् आत्मानुचरस्य एकमेव पदम् एक समस्तपदमस्ति। समस्तपदम् आत्मानुचरस्य हाँ, भावं जिज्ञासमाना मुनिः कीदृशमस्ति जिज्ञासमाना? शाणच् शाणच्। मान अस्ति चेत् प्रायः शाणच्। मुनिहोमधेनुः हाँ, गङ्गाप्रपान्तान्त विरूढशष्पम् एकमेव पद समस्तपदम् अत्र कति पदानि सन्ति अन्तर्गतम्? गङ्गाप्रपात अन्त विरूढशष्पम् पञ्चपदानि सन्ति। गङ्गा, पात, अन्त, विरूढ, षष्ठम्। गौरी गुरोः हाँ, गह्वरम् आविवेश उत्तमम्। अन्येद्युः आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गङ्गाप्रपातान्त विरूढषष्ठं गौरीगुरोः गह्वरम् आविवेश। अस्मिन् श्लोके अन्वयक्रमे एव अस्ति मोर आर् लेस् किल। क्रियापदमन्ते अस्ति। किमपि सा ज्ञातुम् इच्छति, तदर्थं किमपि सदृशं गुहां प्रविष्टवती। So it's more or less already in the Anvaya. It reads like a Vakyam. सामान्यार्थं सर्वेभ्यः अवगतं वा? तदनन्तरं सन्धिविच्छेदम्। सन्धिविच्छेदम् एतद् दृष्ट्वा वदन्तु। अन्येद्युः सो विसर्गसन्धि रेफादेश then भावं जिज्ञासमाना अनुस्वारसन्धिः प्रपात अन्त सवर्णदीर्घसन्धि षष्पम् अनुस्वारसन्धि गौरी राइट गौरी गुरोः विसर्गस्य रेफादेशसन्धि and that's it. अत्र क्षम्यता, वृद्धिसन्धिः अपि अस्ति। अन्य एधुः, एधुस् इति तस्य प्रातिपदिकमस्ति। एधुस्, अन्य एधुः, अन्येधुः वृद्धिसन्धिः अस्ति। तदनन्तरम् अन्येद्युः, मयापि टङ्कणदोषं कृतम्। अन्येद्युः आत्मानुचरस्य विसर्गस्य रेफादेशः गङ्गाप्रपात अन्त सवर्णदीर्घसन्धि गौरीगुरोः परं
विसर्गस्य रेफादेशः गह्वरम् आविवेश गह्वरमाविवेश अत्रापि सवर्णदीर्घसन्धिः अस्ति अत्र अनुस्वारसन्धिः अस्ति अन्येद्युः नूतनपदमस्ति अहमेव वक्ष्यामि अव्ययम् अस्ति अन्य एधुस् अग्रिमदिने दिवसान्तरे अन्यस्मिन् अहनि अन्यदिने एतत् सर्वं पर्यायपदानि आत्मानुचरस्य आत्मानुचरस्य स अकारान्त पुल्लिंग आत्मानुचर शब्दस्य षष्ठी विभक्ति एकवचनम् अर्थः कः कस्य विषये अस्ति अत्र दिलीपस्य विषये उत्तमं दिलीपस्य भावं सा जिज्ञासमाना अस्ति अतः सा गह्वरम् आविवेश आम् स्वस्याः सेवायां निरतस्य दिलीपस्य आत्मानुचरस्य आत्मा अत्र आत्मा कस्य विषये अस्ति दिलीपस्य विषये न न न न आत्मस्य अनुचरः तस्य दिलीपः कस्याः आचरं करोति अनुचरं करोति क्षम्यताम् आत्मस्य अनुचरं करोति अत्र नन्दिन्याः अनुचरं करोति सो हियर आत्मा रेफर्स टू नंदिनी सो नन्दिन्याः सेवायाम् अस्ति दिलीपः तस्य विषये आत्मानुचरस्य इति पदम् उपयुज्यते भावम् अकारान्त पुल्लिंग भावशब्द द्वितीया विभक्ति एकवचनम् अर्थः कः भावम् इत्युक्ते स्वस्य विषये तस्य मनसि कः अस्ति इति भावम् न न सो नार्मल भाव इत्युक्ते किम् इमोशन्स् बट संस्कृते न जानामि कोऽपि प्रयत्नं कर्तुम् इच्छति वा दृढत्वम् अथवा whether he is truly interested in मनसि किम् अस्ति तत् अभिप्रायं सामान्यार्थः अस्मिन् सन्दर्भे दिलीपस्य भक्तेः दार्ढ्यम् अथवा दारुढ्यं so how firm is he in the bhakti towards Nandini एवं अर्थः अस्मिन् सन्दर्भे साधारण अर्थः अस्ति अभिप्रायम् अवगतम् अस्तु अनन्तरं जिज्ञासमान इस प्रथमा विभक्ति एकवचनं किन्तु स्त्रीलिंगम धातु कः ज्ञा धातु सो शाणज प्रत्यय अस्ति यत्र कुत्रापि यस्य पाने इच्छा अस्ति किं वदामः सः कः पातुम् इच्छति पिपासः ज्ञातुम् इच्छति
जिज्ञासः जिज्ञासा तत्सर्वं सन् प्रत्ययः अग्रे अग्रे पठिष्यामः सन् प्रत्ययः so the same thing repeats in a slightly different form in precedence to it न्या इति धातुः अस्ति जिज्ञासा पिपासा एवं so this is a sun pratyaya and then mana ana shanach pratyaya atra न्या सन् शानच् टाप् इति एकः अन्यः प्रत्ययः अस्ति कोऽपि जानाति वा टाप् इत्युक्ते किम् इति अश्वपदस्य स्त्रीलिङ्गरूपं किम् अस्ति अश्वः अश्वा गजः गज गजा गजा सो टाप् इति स्त्री प्रत्ययस्य एकः प्रभेदः सो there is a very certain number of rules that say how to convert a pullinga into a strilinga pada so one of those pratyayas is a tap sadharanataya akarantam agacchati ashva ashvah ashva gajah gaja tatra vadatu Takarah is a sanya for ant iti prayoga. अत्रापि किमपि there are again several divisions several subdivisions बालकः अस्ति तस्य किं स्त्रीलिङ्गरूपं बालिका बालिका किमर्थं बालका इति नास्ति इत्युक्ते अक् बालकः अक् इति अन्ते अस्ति so where there is a ak at the end then in the strilinga it becomes ika e iti agacchati so there are rules for when it becomes e when it becomes a ityadi so all that is covered under tap so sun इत्यस्य अग्रे पठिष्यामः टाप् इत्यस्य विषये समयः अस्ति चेत् पठिष्यामः ज्ञातुम् इच्छन्ति नन्दिनी अनन्तरं मुनिहोमधेनुः सो उकारान्त स्त्रीलिंग मुनिहोमधेनु शब्दः प्रथमा विभक्ति एकवचनम् सो मुनिहोमधेनु तो तपस्विस् मुनि स्ट्रेट फॉरवर्ड ओके तपस्वी सो तपसा यज्ञस्य धेनुः यज्ञार्थं धेनुः यज्ञार्थं धेनुः वसिष्ठस्य यज्ञोपकर्त्री गोः नन्दिनी यज्ञोपकर्त्री सो यज्ञस्य विषये उपकर्त्री सा अस्ति कर्त्री सो शी इज तस्याः दधि इति यज्ञे उपयोगं भवति किल सो दट इज he is a yajñopakartri so her milk etc are used in the yajna so she is a yajñopakartri who is she nandini अत्र मुनि अस्ति अतः वसिष्ठस्य यज्ञोपकर्त्री
अत्र अवगतं वा सर्वेभ्यः? अवगतं महोदय, यज्ञोपकर्त्री एवं समस्तपदं। सत्यं। विग्रहं किं भवति? यज्ञस्य उपकर्त्री, हाँ, यज्ञोपकर्त्री, but उपकर्त्री is is it उपकारं करोति? उपकारं करोति इति उपपदसंज्ञकं वा? प्रायः द्रष्टव्यम्। अनन्तरं गंगा प्रपात अंत विरूढ़ शष्पम. शष्पम इज अहं न जानामि पुल्लिंग और नपुंसकलिंगम. नपुंसकलिङ्गं। नपुंसकलिंगम अकारांत नपुंसकलिंगम द्वितीया विभक्ति एकवचनम. प्रातिपदिकं किं? गंगा प्रपातांत विरूढ़ शष्प. शष्प। अर्थं वक्तुं प्रयत्नं करोतु। गंगा जाह्नवी प्रपात जलपातम् अस्ति। जाह्नवी जलप्रपाते उत्पन्नं घासं कोमलं घासं. नूतनं घासं। विरूढ वीरुः इति धातुः अस्ति। प्रपातः इत्युक्ते जलपातः। विरूढ वीरुः त्वान्तपदमस्ति। जातः, so that which is born at the end of the jalapata, so where the jalapata falls ityarthah, tatra trunam jatah. तृणं सस्यं कीदृशं तृणं? बालतृणं। नूतनं तृणं। सस्यम् इति वक्तुं शक्यते वा महोदय? Sasyam is not for grass, no, it is for a plant, I think. Plant, okay. गंगायाः जलपातस्य समीपे नूतनतया प्ररूढैः बालतृणैः युक्तं. So this is important. It is not talking about the trunam. Yuktam. So kimapi asti, anyam kimapi padam asti. So it is talking about something else. So that thing which has all these new tender grass which grows at the waterfall, at the base of the Ganga's waterfall. So what is that? That is referring to Gahvaram. बहुव्रीहि. उत्तमम्. So this whole thing, Ganga Prapatanta Virudha Shashpam iti Visheshanamasti. Gahvarasya Visheshanam. Atra Shashpasya Vishaye na vadati kavihi. Ataha etat yeshaha bahuvrihi samasah. Uttamam. अवगतं वा सर्वेभ्यः? अवगतं महोदय। रोहिणी महोदय अवगतं वा? महोदय नमस्ते महोदय। नमस्ते। प्रशांत महोदय अवगतं? आं महोदय। राजश्री महोदय? आं महोदय। अस्तु, धन्यवादः। अग्रे। गौरी गुरोः उकारान्त पुल्लिंग गौरी गुरु शब्दः षष्ठी विभक्ति एकवचनम्. पार्वत्याः गुरुः. सो पार्वत्याः गुरो हिमालयस्य. उत्तमम्। अत्र गुरुः वदतु। गुरुः इति पितुः अन्य अपरनाम। एवं वा?
Yeah, Vasau, I now Smarami, Saumya Mahodeye, Uttavati, Raghuvamsha Mahakavye, Patika-समये. परन्तु अत्र गुरुशब्दं किम् उपयुक्तं? पितुः, गौरी पितुः किमर्थं नास्ति? What is the Well, significance of Gauri Guru is the Alankara, Shabda अलङ्कारार्थम् अस्ति वा? Alankara, Guru, but yeah. अस्तु अस्तु अस्तु। But Parantu Pituhu, other name is Guru. अस्तु, पिता इत्यस्य गुरुः इति अस्ति। किमर्थम् अहं पृच्छामि इत्युक्ते यदा वयं भगवद्गीतां पठितवन्तः तत्र अर्जुनस्य विषये कृष्णः सर्वदा एकमेव नाम न उपयुज्यति किल। यदा कदा पार्थ इति वदति Kaunteya. इत्यादि। So I thought maybe it has some significance. But Alankara, Gauri Guru is it's a Shabda Alankara. I Alankara. think it sounds nice. Sounds very nice. It's such a brilliant sloka, God. Satyam. Gahvaram. We all Gakaraha asti. See Gauri Guru ho Gahvaram. Tamam. Satyam. Ga. Who else uses such play with padas? See again, Ganga Pravaha Gauri Guru ho Gahvaram. See, it's like a cascade. Satyam. We can see this in somebody else's shlokas. So much rhyming, so much play with padas. Very Vedanta Deshika slokas are also beautiful. astu. Adi Shankaracharya's also Oh, yes. very playful. Bhujanga, Bhujanga slokaha, like Subramanya Bhujangam and that one on Saraswati, absolutely gorgeous. Anantaram preshayatu mahoday, militva aswadayamah. Yeah, it's beautiful. Gahvara, I think Pullinga Shabda. Pullinga, Akaranta Pullinga, Gahvara Shabda, Dvitya Vibhakti, Ekvachanam. Guham. Napumsakalingam pashyamah. Okay. Guham. Guham. Dvitiya vibhakti asti guham. Satyam. Avivesha. Shamyata. Gahvaram. Etat padam vayam itah purvam api društavantah. Ekam geetam asti. विभक्ति विषये यदा वयं पठितवन्तः तस्मिन् समये एकं गीतमपि दृष्टवन्तः तत्र गह्वरम् आगच्छति। कोऽपि स्मरति वा? मनसा सततं स्मरणीयम्। गहनारन्धे किमपि स्थिता गह्वरं तत्र मया सञ्चरणीयम्। गहनारन्धे एकक्षरम् इट विल लीड मी नो। लोकहितं मम करणीयं सत्यं। गहनारण्ये घनान्धकारे अत्र अस्ति। गहनारण्ये घनान्धकारे
बन्धुजनाये स्थिता गह्वरे तत्र मया सञ्चरणीयं लोकहितं मम करणीयम्। इदानीं स्मरणे आगच्छति वा? गह्वरम् Through Adi Shankaras. Eva? Na? श्रीधर भास्कर वर्णेकरः Oh, Varnekara. आधुनिकगीतमस्ति एतत्। Sagare Dharani. Oh, उत्तमं गीतं, सुन्दरं गीतं। Sundaram, Sundaram. आविवेश क्रियापदमस्ति। आ is a upasarga. धातुः कः? Pravishtavati, so wish. विश् उत्तमं। Lit lakara. लिट् लकार। प्रथमा पुरुष एकवचनम। अर्थः प्रविष्टवती। प्रविष्टवती, प्रविशन्ति, प्रविशति, प्रवेशं कृतवती, सर्वं सत्यं। कर्तरि लिट् परस्मैपदी प्रथमा पुरुष एकवचनम्। उत्तमं, सुलभमेव किल, सर्वाणि पदानि सुलभानि एव किल। किन्तु अभ्यासं करणीयम्। सत्यं। समासानां विषये कः कर्तुम् इच्छति? धन्यवादः हर्षा महोदय। धन्यवादः। राजश्री महोदय, भवती प्रयत्नं करोति वा? अस्तु महोदय, प्रयत्नमेव करोमि। प्रयत्नमेव वयं सर्वे कर्तुं शक्नुमः। आत्मानुचरस्य आत्मानम् अनुचरत् यः आत्मानम् अनुचरति तस्य कीदृशः समासः? आत्मानुचरम् कर्मधारः एव, तत्पुरुष आत्मानुचरः, अनुचरः कर्मधारः। शनैः चिन्तयतु। आत्मानम् अनुचरति, अनुचरः। अत्र अर्थं दर्शयामि। स्वस्याः सेवायां निरतस्य दिलीपस्य। अत्र आत्मा इति स्वस्याः इत्युक्ते नन्दिन्याः। आत्मा इस् रेफरिंग टू नंदिनी, नंदिन्याः अनुचरः। न महोदय। कोऽपि वक्तुम् इच्छति वा? षष्ठी तत्पुरुष। विग्रहं किम्? आत्मानम् अनुचरति इति आत्मानुचरः तस्य। That is not vigraha for षष्ठी, right? आत्मनः अनुचरः तस्य। आत्मनः अनुचरः तस्य, षष्ठी तत्पुरुषः। सत्यम्। महोदय, अत्र कर्मधारयः न भवति वा? आत्मनः अनुचरः इत्युक्ते अनुचरः is directly referring to Dilipa. It's like Dasharatha Putraha. So Putra is not directly using the name Rama, Parantu Saha Putraha. Atrapi Saha Anucharaha eva. So it is not referring to something else. Ataha Tatpurushaha. कर्मधारयः इति, यतः तत्रैव अनुचरः इति दिलीपस्य विवरणमस्ति। अस्ति। अत एव तत्पुरुषः। सत्यम्।
अनुचरः साक्षात् दिलीपः एव. It is not referring to somebody else. Same like Dasharathasya putraha. So even though it is not referring to Rama by name, it is using the word putra. But we know Sandarbhanuserena Rama va Lakshmana va kopi. But it is referring to that individual. एवमेव अत्रापि पूर्वस्मिन् श्लोके अपि अस्ति. So far we have seen that this Anuchara is referring to Dilipa. He is always following Nandini. So Anucharaha साक्षात् दिलीपस्य विषये एव अस्ति. अतः बहुव्रीहिः न. अवगतं वा? There is, I also get confused between Karmadharaya and just the plain Tatpurusha. So, I will. कर्मधारय महोदय. So Karmadharaya va kim katham? अहं चिन्तितवती कर्मधारय समासे यस्य वार्ता न यस्य उपरि विषयमस्ति तस्य that word comes there. तस्य पदम् अत्र स्थापितम् अस्ति. तो दिलीपस्य अत्र प्रसङ्गम् अस्ति. विशेषणं नास्ति, परन्तु दिलीपस्य प्रसङ्गम् अस्ति. अनुचरः इति अत्र पदम् अस्ति. अतः अहं चिन्तितवती कर्मधारयः इति. सत्यं. So that is a good logic. Parantu purvapadamapi drashtavyam. So purvapadam there helps us distinguish between Tatpurusha and Karmadharaya. Well, first of all, whether it is Bahuvrihi or not, and then between Karmadharaya and Tatpurusha. So the way I distinguish between Bahuvrihi and Tatpurusha is, even though it is not referring to that object which we are talking about directly by name, but if it is referring to that object directly, then it is not Bahuvrihi. Pitambaraha. It is not talking about Ambara, it is not talking about Pita, but it is talking about somebody else, Vishnu, Krishna, whoever. Parantu, same way, Dasharatha Putra, if you take, it is not talking about Dasharatha Satyam, but it is talking about Putra. Directly it is talking about Putra. Even though it is not calling it Rama or whatever, it is referring to Putra, directly Putra. Evameva atrapi anucharaha. So it is Tatpurusha. Whether it is Karmadharaya or not, look at the Purva Pada. If it is a Visheshana, then Prayaha Visheshana Purva. Aduna Bhavan eva Pitambara Mahoday. Satya. Atra Etat kim? No, Etat kim? Vastram. Parantu Tasya Varnam Pitambaram asti kila. Tasya samasah kaha? Pitam Vastram Karmadharaya. Pitam Ambaram. Pitambaram. Aham Pitambaram dharami ataha aham Pitambaraha bahuvrihi. Evam. Avagatam. Prashant Mahodaya, किम् अस्ति वदतु? कर्मधाराय पुनः एक वारं So प्रश्नः आसीत् किमर्थम् आत्मानुचरः कर्मधारयः न. अत्र आत्मा इति अनुचरस्य विवरणं विशेषणं नास्ति. नीलमेघः अत्र मेघस्य विवरणमस्ति नीलवर्णे अस्ति इति. दशरथपुत्रः
पुत्रः तत्र क्षम्यतां नीलमेघ नीलमेघ बहुव्रीहि नील दशरथस्य पुत्र तत्पुरुष षष्ठी तत्पुरुष. So that is the difference here. Atmanah anucharaha, follower of Nandini. So that is not that. I mean, technically it is Tatpurusha तत्पुरुष because Karmadhara is under Tatpurusha only, but it is not Visheshana Purvapada. It is Kshamatam. It is not Karmadharaya. It is Shashti Tatpurusha. Idanim give one this this is clear, but this karm dharaya, can you give one example in the same context and make it more clear? Sorry. Dhanyavad Mohan. same context ityukte. No, like one example, like tat bahuvrihi neela megha Neelam tatpurusha dasharathasya putra karm dharaya udaharanam. No. Neelamegha bahuvrihi na karmadharaya. Neelaha megha. That cloud. Neelam ambaram yasya saha. Okay. Pitam vast yasya saha. Peetambaraha, Peetam ambaram yasya saha. He whose clothes are yellow in color, Peetambaraha. Peetam ambaram. So, tat kim bhavati? Yellow cloth. If you want to say yellow cloth, Peetam ambaram kim bhavati? Then it is karm dharaya. What type of karmadharaya? What is the relation between Pita and Ambara there? It's color. It's a description ambaram. of cloth. Description of Visheshana Purvapada Karmadharaya. Avagatam? Modi. Dhanyavad. Munihoma Dhenuhu. Muni Homa Dhenuhu. Munehe Homaha Muni Homaha. Tashti Tatpurusha. Muni Homasya or Muni Homasya Dhenuhu Muni Homa Dhenuhu. Tashti Tatpurusha. Sa तथापि कर्तुं शक्नुमः परन्तु अत्र साधारणतया होमधेनुः इति अस्ति. So it might be better if we do homadhenuhu first. So homasya dhenuhu homadhenuhu kasya homadhenuhu munehe homadhenuhu. So homadhenuhu can belong to anybody. But this is not referring to munehe homam. So this is referring to dhenu. What type of dhenu? Homa dhenu. Whose homadhenu? Muni. Muni is homadhenu. So if you take it that way, I think it is better. Because it is not munehe homam. Right? So dhenu, kamadhenuhu asti, homadhenuhu asti. So different types of dhenus are there. One in which is not used for homa. So one which is used only for milk, for example. Not all dhenus are homadhenus. So I think it's better to do homasya dhenuhu homadhenuhu. And then kasya homadhenuhu munehe homadhenuhu. So we have seen this before also. We don't always have to do first and second and then second and third and then third and fourth. Evam karaniyam iti nasti. Artham ashritya, where it makes sense, that is how you do the samasa. Asmin pade api drishyate. Aham darshayami. Homartham homaya dhenuhu ityapi vaktum shaknumah. Homaya Dhenuhu.
चतुर्थी Mahodaya. So see the प्रायः अश्वः in अश्वमेधयागः अश्वः उपयुज्यते तत्र the अश्वः is given as a sacrifice or a bali. So that would be different. What would be the Vigraha Vakyam? It's only अनन्तरं एतत् दीर्घं पदम् अस्ति अन्तिमे कुर्मः गौरी गुरोः गौरेः गुरुः तस्य गौरेः गुरुः तस्य उत्तमं गौर्याः गौर्याः गुरुः तस्य समासनाम किम् गौर्याः अस्तु षष्ठी तत्पुरुष अन्तिमं दीर्घं पदमस्ति गंगा प्रपातान्त विरूढ षष्ठम् गंगात् प्रपात इत्युक्ते वाटर्फाल् जलपातः गंगायाः प्रपातः उत्तमं गंगायाः प्रपातः गंगा प्रपातः कीदृशः समासः षष्ठी तत्पुरुष उत्तमं गंगा प्रपातस्य अन्तः गंगा प्रपातान्तः उत्तमं षष्ठी तत्रापि षष्ठी तत्पुरुष गंगा प्रपातान् अन्ते प्रपातान्ते विरूढः सप्तमी तत्पुरुषं प्रपात अन्ते विरूढः विरूढं प्रपातान्त विरूढं सप्तमी तत्पुरुषं प्रपात अन्ते विरूढः षष्ठम् at the end or in वदत् गंगा प्रपातान्ते विरूढ प्रपातान्त विरूढम् अथवा विरूढस्य तदेव भवति सर्वं मिलित्वा एतत् पदं कस्य विषये अस्ति संपूर्णं पदं गंगा प्रपातान्ते विरूढ षष्ठम् it's about the grass which grows on the Gahvaram. No. अर्थं पठतु गंगायाः जलपातस्य समीपे नूतनतया प्ररूढैः बालतृणैः युक्तं गह्वरम् अहम् इतः पूर्वम् उक्तं मया युक्तम् अत्र कीवर्ड् अस्ति युक्तं so that which has these type of grasses so what is it बहुव्रीहि कस्य विषये अस्ति एतत् गह्वरम् गह्वरस्य विशेषणमस्ति what type of गह्वरं गंगा प्रपातान्त विरूढ षष्ठम् महोदय यथा भवता उक्तं विरूढं षष्ठम् then you can go to Ganga Prapatanta. Ante, let Rajeshri Mahodaya finish first and then we'll go for options. समस्त पदस्य किं भवति महोदय बहुव्रीहि समासं विग्रहं किं भवति गंगा प्रपातान्त विरूढ षष्ठम् यस्मिन् तत् यस्मिन् गह्वरे गंगा प्रपातान्त षष्ठं विरूढयति तत् गह्वरम् उत्तमं
कीदृशः बहुव्रीहिसमासः? यस्मिन् सप्तमी सप्तम्यर्थ समानाधिकरण बहुव्रीहि। उत्तमम् उत्तमम् अस्ति। उत्तमम्। अत्र प्रायः षष्पाणि इति वदामः चेत् साधुः भवति, बिकास् इट्स् नाट् जस्ट् वन् ग्रास् किल। विरूढानि षष्पाणि, it's better if you do it that way. So there are two ways of doing this samasa. Yatha Rukmini Mahodayaya Uttam. So we do Ganga Prapatanta. Until here it is fine. Tadanantaram Virudhani Shashpani Evam Yadi Kurmaha Chet विरूढानि, अत्र टङ्कणदोषः अस्ति, विरूढानि षष्पाणि विशेषणपूर्वपदकर्मधारयः विरूढषष्पाणि इति अस्ति। तदनन्तरं गङ्गाप्रपातान्ते विरूढषष्पाणि यस्मिन् तत् तत् किमर्थं तृतीयाविभक्तौ अस्ति। सो अत्र सप्तम्यन्त समानाधिकरण बहुव्रीहिः अस्ति। So this is one way, and this is the way that Rukmini Mahodaya said, and the way you said, Rajashri Mahodaya, is Ganga Prapatante Virudhani Saptami Tatpurusha Tadanantaram Ganga Prapatanta Virudhani Shashpani Yasmin Tat Evamapi Kartum Shaknuha Dvedha Bhavati Vigraham. सर्वेभ्यः अवगतं वा? अवगतं महोदय। अस्तु महोदय। सुन्दरमस्ति किल पदं? बहु सुन्दरं, बहु सुन्दरं। गंगा प्रपातान्त विरूढ षष्पं गौरी गुरोः गह्वरम्। कोशे यदि पश्यामः षष्पम् इत्यस्य अर्थं कोशे पश्यामः चेत् एतदेव उदाहरणं दीयते तत्रापि। सो मया दृष्टम् इतः पूर्वमपि कानिचन पदानां अर्थं कोशे it's taken from Raghuvansha shlokas directly. So he probably was, the Kalidasa was the first to use those kinds of padas. So when they talk about the etymology, they, not the etymology, but where it is used, they directly quote all these shlokas. So my suggestion is look at all these padas in the kosha. There is a lot more we can learn from just looking at the kosha. Astu Akanksha Kramena Anmayam Kurmaha. Atyantam Sulabham Asti. Very straightforward. Rukmini Mahodaya, Bhavati Karotu. Dhanyavada Rajashri Mahodaya. क्रियापदम् आविवेश, खा आविवेश, मुनिहोम धेनुः आविवेश, कीदृशा मुनिहोमधेनुः जिज्ञासमाना मुनिहोमधेनुः कीदृशी मुनिहो जिज्ञासमाना खम जिज्ञासमाना भावं जिज्ञासमाना कस्य भावम् आत्मानुचरस्य भावम् and then kutra anyedhyuh is when Agrimadine. Agrimadine. So kasmin, no, what is the kaha shabda? It's not kasmin. Kada. No, kada. I'm sorry. Kada जिज्ञासमाना अन्येद्युः न कदा जिज्ञासमाना न कदा आविवेश कदा आय
Oh, So, kada avivesh. when Kada. did she enter? Next day. She didn't Okay. become a jigyasamana next day. Evam na. Okay. Anye Jihu avivesh. And then, the next is ka, kam avivesha, gahvaram avivesha, ki, kasya gahvaram, gauri guroho gahvaram, कीदृशं गह्वरं गंगा प्रपातांत विरूढ़ सष्पम गह्वरम आविवेश. उत्तमम् उत्तमम्. कं जिज्ञासमाना भावं जिज्ञासमाना कस्य भावम् आत्मानुचरस्य कदा आविवेश अन्येद्युः आविवेश कम् अथवा कुत्र आविवेश गह्वरम् कीदृशं गह्वरं गंगा प्रपातांत विरूढ़ सष्पम कस्य गह्वरं गौरी गुरोः गह्वरम्. अत्र for my understanding, whenever I find some pada and there is a Visheshana, I immediately ask the Visheshana Prashna. So, Rukmini Mahodaya, you said Kasya Gahvaram and then Kidrusham Gahvaram. That is also correct. There is no standard rule that says you have to ask the Prashna in a particular order. I'm saying for me, what works is put the Visheshana immediately after the Vishesham. So that is better, Mahodaya. It is better. I see your reasoning. अत्रापि मुनिहोमधेनुः अस्ति कीदृशी मुनिहोमधेनुः जिज्ञासमाना होमधेनुः. अस्तु अस्तु. अत्र प्रश्नाः सन्ति वा? अस्तु अग्रे अन्वयक्रमं वदतु. आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः अन्ये द्युः गंगा प्रपातांत विरूढ़ सष्पम गुरोः गौरी गुरोः गंगा प्रपातांत विरूढ़ सष्पम गह्वरम् आविवेश. उत्तमम्. अन्येद्युः आत्मानुचरस्य भावं जिज्ञासमाना मुनिहोमधेनुः गौरी गुरोः गंगा प्रपातांत विरूढ़ सष्पम गह्वरम् आविवेश. उत्तमम्. So again, the way I construct this is I start with the Kriya Padam, then I add the Karta, and then I add the Karma if there is a Karma, and then for the Karta and the Karma I keep adding the Visheshana if there are any, and then the other things fall into place. That is how I construct this Vakyam, but your way is also correct. For me, this reads more easy. अस्तु. तात्पर्यम् एकमेकं पदं चित्वा तस्य प्रतिपदार्थम् अत्र स्थापयतु. तात्पर्यम् आगच्छति. परीक्षार्थं किमपि अन्यं भावं प्रदर्शयतु. अत्र किमर्थं सा जिज्ञासमाना अस्ति, किमर्थं दिलीपस्य आत्मानुचरः इति विवरणमस्ति. एतत् सर्वं लिखतु. परीक्षायाम् एवं लिखतु. केवलं सब्स्टिट्यूशन् एव मा कुर्वन्तु. किञ्चित् सन्दर्भमपि प्रदर्शयतु परीक्षार्थम्. अस्तु महोदय, the क्रमः प्रथमं वाक्यविश्लेषणं कृत्वा तदनन्तरं समासविषये आम्. प्रतिपदार्थसमये अपि समासं लेखितुं शक्नुमः. तदपि सुलभम् अस्ति. It becomes very big. It becomes so big. Satyam. So there is no particular order in which you have to do the whole thing.
If you look at Soumya Mahodaya, she does it differently. If you look at that Pustakam, which one? Gita Praveshaha, there they do it slightly differently. Sankshepa Ramayana, they do it differently. Each Pustakam has a different style. You do it the way you want, it makes you understand. अस्तु मया गन्तव्यं कार्ये किञ्चित् मेलनमस्ति राजश्री महोदय मङ्गलश्लोकं कृपया करोतु तदनन्तरं समापयामः ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ श्री गुरुभ्यो नमः हरिः ॐ धन्यवादः महोदय सर्वेभ्यः धन्यवादाः गृहकार्ये मया एकं